एक बार बाबा विश्वनाथ के श्री चरणों में प्रणाम करिए। बोलिए नमः पार्वती पते हर हर महादेव। श्री गणेशाय नमः। श्री गणेशाय नमः। मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलाय तनो हरि मंगलम भगवान शंभो मंगलम त्रिकवध्वज मंगलम पार्वतीनाथ मंगलाय तनो हरः मंगला भगवती देवी मंगला सिंहवाहिनी मंगला सिद्धिदात्री च सर्वमंगलमांगला विन्ध्यस्थां विन्ध्यनिलयां विन्ध्यपर्वतवासिनी योगिनीं योगमायात्मां चण्डिके प्रणमाम्यहम्। अधतिराचम्य ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। हस्तौ प्रक्षाल्य ऋषिकेशाय गोविन्दाय नमो नमः। जजमानस्य शरीरपवित्रीकरणम्। ॐ अपवित्रः पवित्रो वा सर्वावस्थां गतो विवा यः स्मरेत पुण्डरीकाक्षं स वायाभ्यन्तरः शुचिः। ॐ पुण्डरीकाक्षः पुनातो पुण्डरीकाक्षः पुनातो पुनातु पुण्डरीकाक्षः। जजमानस्य ललाटे स्वस्ति मङ्गलतिलककरणम्। ॐ स्वस्ति न इन्द्र बृहस्पतिः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समिहसि ततो नो अभयं पुरुषन्नः पुरुप्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु। विश्वे सम्माधवं दण्डे दण्डपाणिं च भैरवं वन्दे काशीगुहां गङ्गा भवानी मणिकर्णिका वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरं सरस्वती प्रणम्यादौ धर्मकामार्थसिद्धये इष्टकामार्थसिद्धये स्वस्ति श्रीमन्महागणाधिपतये नमः। मङ्गलमन्त्रां समर्पयामि। मङ्गलमूर्तये नमः। दक्षिणहस्ते जलाक्षद्रव्यं चादाय संकल्पः कुर्यात्। सूर्यः सोमो यमः कालो महाभूतानि पञ्च च एते शुभ शुभ श्रेय कर्मणो नवसाक्षिणः। ॐ विष्णुः कृष्णः विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुः राज्ञा प्रवर्तमानस्य अद्य श्री ब्रह्मणो अहं द्वितीयोपरार्धे श्री श्वेतवाराहकल्पे वैवस्वमन्वन्तरे अष्टाविंशत्तमे युगे कलियुगे कलिप्रथमचरणे जम्बुद्वीपे भूर्लोके भरतखण्डे भारतवर्षे आर्यावर्तैकपुण्यप्रदेशे उत्तरप्रदेशान्तर्गताभिमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते भागीरथ्याः।